अग्निरन्वादधाति नगरस्योऽन्यमग्निं मृडयति आद्यं मृडमेषां बृहूतं पुरस्कृतान् तदमेकाक्षरं ब्रह्मदत्ता व्यक्तिभं सनातनं हरिः ओम्। शिवागमस्तोत्रप्रिया शिवागमस्तोत्रम् अवतारय। आराधयामि सन्निभमात्मलिङ्गं मायापुरीकृतदवङ्गतसन्निविष्टं शुद्धानदीविमलच्चित्तजलापुटेः नित्यं समाधिकुसुमैः पुनर्भवाय तद्नैकल्पितमासनं हिमजलस्नानं च दिव्याम्बरं नानारत्नविभूषितं जालीचम्पकपुष्पं च धूपं तदा दीपं देवदयानिधे पशुपदे कल्पितं गृह्यताम् सौवर्णेन वरदखण्डरते पात्रे घृतं वायसं पक्षं पञ्चविधं वजोदधीतं रम्भाबलम्बाणकं स्वीकुरु छत्रं सामकजोर्जुगं यथानं दामर्षगं निर्मलं वीणाभे मृदङ्गकोकलकला गीतं च नृत्यं